अत कैवल्यपादः जन्म औषधि मंत्र तप समाधिजा सिद्धयः जात्यंतर परिणाम प्रकृत्या पूरात् निमित्तम प्रयोजकम् प्रकृतीनां वर्णभेदस्तु तथ क्षेत्रैकवत् निर्माणचित्तानि अस्मितामात्रात् प्रवृत्तिभेदे प्रयोजकम् चित्तमेकमनेकेषाम् तत्त्वध्यानजम् अनाशयम् कर्म शुक्लाकृष्णम् योगिन त्रिविधमितरेषाम् तत तद्विपाकानु गुणानामेव अभिव्यक्तिः वासनानां जाति देशकाल व्यवहितानामपि आनन्तर्यम् स्मृति संस्कारयो एकरूपत्वात् तासाम् अनादित्वम् चाशिषो नित्यत्वात् हेतुफल आश्रय आलम्बनै संगृहीतत्वात् येषामभावे तदभावः अतीतानागतम् स्वरूपतः अस्ति अद्वभेदात् धर्माणां ते व्यक्त सूक्ष्माः गुणात्मानः परिणामैकत्वात् वस्तुतत्त्वं वस्तुसाम्ये चित्तभेदात् तयोर्विभक्त पन्थाः न चैक चित्ततन्त्रम् चेद्वस्तु तदप्रमाणकम् तदा किं स्यात् तदुपरागा